कारके ध्रुवमपाये पादानं भित्रार्थानां भयहेतुः पराजेरसोढः वारणार्थानामीप्सितः अन्तर्धौ येनादर्शनमिच्छति आख्यातोपयोगे जनीकर्तुः प्रकृतिः भुवः प्रभवः कर्मणाजमभिप्रैति ससम्प्रदानं रुच्यर्थानां प्रीयमाणः श्लाघनुस्थासपाङ्गीप्स्यमानः धारेरुत्तमर्णः स्पृहेरीप्सितः क्रुधद्रुहेर्षास्वार्थानां यं प्रतीकोपः क्रुधद्रुहोरुपसृष्टयोः कर्म राधिक्षोर्यस्य विप्रश्नः प्रत्याभ्याङ्श्रुवः पूर्वस्य कर्ता अनुप्रतिगणश्च साधकतमं करणं दिवः कर्म च परिक्रयणे सम्प्रदानमन्यतरस्याम् आधारोऽधिकरणम् अधिशिंस्थासां कर्म अभिनिवेशश्च उपान्वध्याङ्बसः कर्तुरीप्सिततमं कर्म तथा युक्तं चानीप्सितम् अकथितं च गतिबुद्धिप्रत्यवसनार्थशब्दकर्माकर्मकाणामणि कर्तासनो ह्रीक्रोरन्नतरस्यां स्वतन्त्रः कर्ता तत्प्रयोजको हेतुश्च इति कारकप्रकरणम्। नमो नमः। अष्टाध्यायीग्रन्थे कारकप्रकरणे 32 सूत्राणि सन्ति। धन्यवादाः।